तत्सर्वं कथयामि ते नारदौवाच मृत्युलोके जनाः सर्वे नानाक्लेशसमन्विताः नानायोनि समुत्पन्ना पञ्चन्ते पापकर्मभिः तत्कथं सवै नाथारूपायेन तद्वद श्रोतुमिच्छामि तत्सर्वं कृपास्ति यदते मये श्रीभगवानुवाच साधुकृष्टं त्वया वत्स लोकानुग्रहकाङ्क्षया यत्कृत्वा मुच्यते मोहात् तत्सर्वं वदामि ते व्रतमस्ति महत्पुण्यं स्वर्गे मरते च दुर्लभं तव स्नेहान्वया वत्स प्रकाशक्रियते धुना सत्यनारायणस्यैव व्रतं सम्यक् विधानतः कृत्वा सद्यः सुखं भुक्त्वा परप्रमोक्षमाज्ञात श्रुत्वा भगवद्वाक्यं नारदो मुनिरब्रवीत नारदौवाच किं फलं किं निधानं च कृतं केनैव तत्प्रथमस्तत्सर्वं विस्तरात् ब्रूहि कदा कार्यं व्रतं प्रभो श्रीभगवानुवाच दुःखशोकादिशमनं धनधान्यप्रवर्धनं सौभाग्यसन्ततिकरं सर्वत्र विजयप्रदं यस्मिन् कस्मिन्